प्रिय मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च संस्कृतवार्ताः श्रोतुं सम्प्रति वार्ताः श्रूयन्ताम्। तृतीयवारं नरेन्द्रमोदिः प्रधानी जून् 8 दिनाङ्के प्रमाणवचनं नवदेहली एनडीए मित्रपक्षः सरलबहुमतं प्राप्य सर्वकारं रचयितुं समर्थः अभवत्। तृतीयवारं श्रीनरेन्द्रमोदिः एव प्रधानी स्थानाय चितो वर्तते। प्रमाणवचन कार्यक्रमः जून मासस्य 8 दिनाङ्के शनिवासरे प्रचलिष्यते इति ज्ञायते। टीडीपी जेडीयू पक्षाभ्यां सह भारतीय जनता पक्षः सर्वकारं रचयेत्। श्रोताराग्रेसरामः प्रधानी स्थानाय त्यागपत्रं नवदेहली श्रीनरेन्द्रमोदिः बुधवासरे प्रधानी स्थानाय त्यागपत्रं स्वस्य सचिवैः सह राष्ट्रपतिभवनं गत्वा राष्ट्रपति श्रीमती द्रौपदी मुर्मू वर्यायै प्रादात्। त्यागपत्रं राष्ट्रपतेः स्वीकृत्य नूतन सर्वकारेण अधिकारवहनपर्यन्तं प्रधानी कार्ये अनुवर्तयितुम् असूचयत्। श्रोतारा अग्रे सरामः। तृतीयावधौ अपि अभिवृद्धिः नवदेहली केन्द्रे एनडीए सर्वकारः तृतीयवारम् अधिकारं प्राप्नोति। एतत् विकसित भारतं सबका साथ सबका विकासाय प्राप्तः विजय इति प्रधानी नरेन्द्र मोदिः अभाषत। निर्वाचन फलितांशस्य प्रकटनायाः अनन्तरं भारतीय जनता पक्षस्य केन्द्र कार्यालयम् आगतवान् प्रधानी। तत्र कार्यकर्तॄन् पुरस्कर्तॄन् च उद्दिश्य निर्वाचनायोगाय अपि अभिनन्दनानि। विश्वस्य बृहन्निर्वाचनं सम्यक्तया आयोगः निरवहत्। सर्वे कर्मकराः तीव्रातपमध्ये एव निर्वाचनकार्यं निरवहन्। भद्रता दलीयाः आरक्षकाः च निष्ठया कार्यम् अकुर्वन्। 260-900 वर्षानन्तरं यः कोऽपि सर्वकारः तृतीयवारं प्रशासनं नाकरोत्। इदानीं प्रथमतया अस्माकं मैत्रीकूटं तृतीयवारम् अधिकारं प्राप्नोति। विधानसभा निर्वाचनेपि एनडीए भव्य जयं प्राप्नोति। ओडिशायां भगवतो जगन्नाथस्य कृपया एनडीए सर्वकारस्य रचना भवति। केरले प्रथमवारं भारतीय जनता पक्षः जयम् असाधयत्। तेलंगाना राज्ये अस्माकं संख्या द्विगुणिता। छत्तीसगढ़ देहली हिमाचल मध्य प्रदेशेषु भारतीय जनता पक्षस्यैव विजयः इत्यवदत्। श्रोतार अग्रे सरः। मिश्र सर्वकारो वा नवदेहली सप्तदशे लोकसभा निर्वाचने यः कोऽपि पक्षः स्पष्टतया बहुमतानि न आप्नोत् इति ह्यः प्रवृत्ता मतगणना सूचयति। समग्रे राष्ट्र सप्तस्तरेषु मतदानं प्रवृत्तम्। तस्य सर्वस्य गणना मंगलवासरे जून 4 दिनाङ्के समभवत्। फलितांशरूपेण एनडीए मैत्रीकूटं 98,200 स्थानानि, एनडीए जेआईए समूह 34,200, अन्ये पक्षतराः पक्षाश्च 17 स्थानानि प्राप्नुवन्ति। अतः लोकसभायां बहुमतानि प्राप्तुं भाजपक्षः असमर्थो भवति। तथापि मित्रपक्षाणां सहकारेण तृतीयवारं राष्ट्रस्य प्रशासनं कुर्यात्। अतः 10 वर्षानन्तरं भारतदेशे इदानीं सम्मिश्र सर्वकारस्य प्रशासनं भवेत्। श्रोतारः अग्रे सरामः। पश्यामः नूतनवार्ता। यः कोऽपि न द्वितीयस्थाने भोपाल सर्वक्षेत्रेषु यः कोऽपि नोटा नन ऑफ द एव इति मतानि अल्पप्रमाणे भवन्ति। परं मध्य प्रदेश प्रान्तस्य इंदोर नगरे इदानीं 2,000,000 2,00,000 नोटा मतानां प्राबल्यम्। अस्मिन् क्षेत्रे भारतीय जनता पक्षस्य शंकर लालवानी 11.6 लक्षं मतानि प्राप्य विजयी अभवत्। द्वितीय स्थाने नोटा वर्तते। कांग्रेस पक्ष अक्षय कांतये चिटिकां प्रादात्। परमक्षय अप्रिल 29 दिनाङ्के नामपत्रं प्रतिस्वीकृत्य भारतीय जनता पक्षं पुरस्करोत्।
अतः अत्र कांग्रेस पक्षस्य अभ्यर्थी एव न अवर्तत, अवधेः समाप्तः इति अन्यस्य नियोजने कांग्रेस पक्षः विफलः सञ्जातः। कांग्रेस पक्षः नोटा नाम्नि मतदानं कर्तुम् असूचयत्। श्रोतारः अग्रे स्तरामः। नीचैर्गच्छत्युपरि च दशा। कालिदासो मेघदूते खंडकाव्ये वदति नित्य सत्य। नित्य सत्यं वदति, किं वदति वयं शृणुमः। कस्य कस्यात्यन्तं सुखमुपनतं दुःखमेकान्ततो वा निचर्गच्छत्युपरि च दशा चक्रे चक्रनेमि क्रमेण। कस्यात्यन्तं सुखमुपनतं दुःखमेकान्ततो वा निचैर्गच्छत्युपरि च दशा चक्रनेमि क्रमेण। भारतवर्षस्य राजकीय क्षेत्रे तदेव पश्यामः। नरेंद्र मोदेः प्रभावतः भारतीय जनता पक्षः स्वबलेन अधिकार सिंहासनारूढं भविष्यति इति निरीक्षा कृता बहुभिः। कांग्रेस पक्षो निर्मूलो भविष्यति इति केचित् अवदन्, किन्तु निर्वाचन प्रक्रियायां तत्सर्वं मिथ्या जातम्। इदानीं भारतीय जनता पक्षो रचयिष्यति सर्वकारं परपक्षहस्तावलम्बनेन इति श्रूयते। कांग्रेस पक्षः मित्रैः साकं प्रबलो जातः। उपशतं स्थानबलं तस्याधुना। मित्रैः सह केन्द्रसर्वकारं च रचयितुं प्रयतते इति श्रूयते। आन्ध्रप्रदेशे जगन्मोहन रेड्डी निरंकुशं प्रभुत्वं करोति स्म। इदानीं तस्य पक्षो धूलिपटः सञ्जातः। तेन पुरा भर्त्सितः चन्द्रबाबू नायडू सम्प्रति अधिकार सिंहासनम् आरोढुं सज्जो वर्तते। भाग्यलक्ष्मी कं कदानुग्रहीष्यति इति को वेति। ओडिशा राज्ये पट्टनायको बहूनि दिनानि शासनं कृतवान्। सः जनप्रियः इति च प्रसिद्धः, किन्तु निर्वाचने जनाः तस्मै मतं न प्रादुः। इदानीं सः निरधिकारः। अतः कस्य भाग्यरेखा कदा उपरि गच्छति कदा अधोगच्छति इति वक्तुं न शक्यम्। अतः एव अधिकार सिंहासनारूढैः गर्वो न करणीयः। यं वयम् अद्य उपहसामः वयमद्य उपहसामः यं कमपि यं वयम् अद्य उपहसामः सः श्वः अस्मान् अपहसिष्यति इति न केनापि विस्मरणीयम्। श्रोतारः अग्रे सरामः। जून 9 तम अंकेन अर्थात जून 9 तमांगेन प्रमाणवचनम्। ग्यांगटॉक सिक्किम क्रांतिकारी मोर्चा मुख्यस्थः प्रेम सिंह तमांग वर्यः जून 9 दिनांके भानुवासरे द्वितीयावधये सिक्किम प्रान्तस्य मुख्यमंत्री भूत्वा प्रमाणवचनं स्वीकरिष्यति। तमांग तत्सचिव संपुटस्य प्रमाणवचन स्वीकार कार्यक्रमः राज्य राजधान्याः ग्यांगटॉक पूर्या पाल्जोर क्रीडांगणे विष्यति। पंचभ्यः वर्षेभ्यः पूर्वं यथा कार्यक्रमः सम्पन्नः तथा इदानीमपि जून 9 दिनांके प्रमाण स्वीकरण महोत्सवः भविष्यति इति तमांग वर्यः माध्यमम् असूचयत्। श्रोतारः अग्रे सरामः। निर्बन्धः स्थापितः तेलवीव प्रवास उद्यम विचारे भारतेन सह कृतकलः माल्डीव्स देशः सम्प्रति इस्रेल देशेन सह अपि तमेव मनोभावं प्रदर्शयन् अस्ति। इस्रेल देशस्य प्रवासिनाम् उपरि अपि निर्बन्धः माल्डीव्स देशेन स्थापितः अस्ति। इस्रेल देशस्य निवासिपत्रयुताः विदेशस्य निवासिपत्रवन्तः इस्रेल देशीयाः स्वदेशं नागच्छेयुः इति माल्डीव्स देशस्य विदेशांग सचिवालयः असूचयत्। एवमेव माल्डीव्स देशस्थान् इस्रेल नागरिकान् अपि देशत्यागाय अकथयत्। इस्रेल देशस्य सेना हमास उग्राणाम् उपरि आक्रमणस्य व्याजेन निष्कपटान् मुग्धान् गाजा प्रदेशस्य जनान् व्यापादयत्।
वर्तयन् वर्तते इति कृत्वा अयं निर्बन्धः अकार्यः। अस्मिन्नेव समये भारतदेशे वर्तमानः इस्रेल् देशस्य दूतावास कार्यालय इस्रेल् देशस्य प्रवासिनः भारतम् आगच्छन्तु इति लक्षद्वीपान् आदीनि विहारधामानि पश्यन्तु इति व्यज्ञापयत्। लक्षद्वीपे विहरतः प्रधानिनः मोदेः चित्रमपि दूतावास कार्यालयेन संयोजितम् अस्ति इति मुख्यवार्ता। श्रोतारः अग्रे सरामः। प्रधानिनो आशय नवदले तृतीयावधौ एनडीए पक्षः रक्षणक्षेत्रं प्रबलं कर्तुम् आत्मनिर्भरतां सर्वत्र योजयितुं भ्रष्टाचारं समूलं नाशयितुं हरितशक्तिवर्धनार्थं प्रयत्नः कायेन वाचा मनसा च करिष्यते इति प्रधानी कार्यकर्त्री सभायाम् अभाषत। श्रोतारः अग्रे सरामः। एनडीए मित्रकूटे स्मः। अमरावती वयं राष्ट्रीय लोकतंत्रकूटं मैत्रीकूटे स्मः। अद्य देहल्यां प्रचलितायां सभायां भागं वहामि इति तेलुगुदेश पक्षस्य नायकः एन चंद्रबाबू नायडू अकथयत्। श्रोतारः अग्रे सरामः। पाकिस्तान पर घोषणा बंधनम चिक्कोडी। कर्नाटकम चिक्कोडी लोकसभा क्षेत्रस्य कांग्रेस पक्षस्य अभ्यर्थिनी प्रियंका जारकिहोली विजयं प्राप्नोत् इति विजयोत्सवः आचरितः। तदा पाकिस्तान देशस्य परतया कश्चन घोषणाम् अकरोत्। अनुक्षणम् आरोपिणम् आरक्षकाः अबध्नन्। जमीर नायकवाडीः बन्धितः। चिक्कोडी आरक्षकालये प्रकरणं पंजीकृतं। प्रिय श्रोतारः अग्रे सरामः। पश्यामः नूतनवार्ता। चारणे चतुर्णां चरम गीतम उत्तरकाशी। चारणे चतुर्णां चरम गीतम उत्तरकाशी वातावरण वैपरीत्यात् कर्णाटकस्य चत्वारः चरणकर्तारः उत्तराखण्डे मरणं प्राप्नुवन्। एते उत्तरकाशीं प्रति चारणार्थं गतवन्तः आसन्। अन्येषां रक्षणकार्याचरणं प्रचलदस्ति इति अधिकारी असूचयत्। प्रियश्रोतारः इति लघुवार्ता। प्रशिक्षक रूपेण नानुवर्ते नवदले भारत क्रिकेट क्रीडायाः समूहस्य साम्प्रतिक प्रशिक्षकः राहुल द्राविड विश्वस्तरीय क्रीडाकूट श्रमनन्तरं प्रशिक्षण रूपेण नानुवर्ते इति स्पष्ट्यकरोत्। क्रीडाकूटस्य श्रमनन्तरं तस्य सेवावधिः समाप्यते। भारतीय क्रिकेट नियन्त्रण मंडल्या नूतन प्रशिक्षकस्य अन्वेषणकार्यम् अपि आरब्धम् अस्ति। द्राविड अपरस्मिन् अवधौ प्रशिक्षक रूपेण नानुवर्तते इति एवं वार्ता प्रसृता आसीत्। अधुना स्वतः स एव माध्यमानां पुरतः अवधेः समाप्तो पुनः अनुवर्तनाय आवेदनं नाकरवम्। नास्ति तत्र इच्छा इति स्पष्टीकृतवान्। प्रिय श्रोतारः अग्रे सरामः। अमरनाथ क्षेत्रे मैसूरु अयोध्यायाः बालराम प्रतिमां निर्मीय देशस्य लक्ष्यम् आकृष्टवान् नगरस्य शिल्पी अरुण योगीराज। इदानीं जम्मू काश्मीरस्य अमरनाथ देवालयाय मैसूरु शैल्यां नंदी विग्रहं निर्मीय पुनः एकवारं देशस्य जनतां समाकर्षत्। नंदी विग्रहं निर्मातुम् अमरनाथ देवस्वम् अरुणं न्यवेदयत्। तदनुगुणं सार्धमासद्वये अरुणः नंदी विग्रहम् अरचयत्। जून मासान्ते अमरनाथ क्षेत्रस्य देवालये हेमोद्भवस्य शिवलिंगस्य पुरतोऽयं नंदी विग्रह प्रतिष्ठाप्येत। अयोध्यायाः बालरामस्य निर्माणाय उपयुक्ता कृष्णशिला इव अत्रापि उपयुक्ता हेमतुषार शीतमारुतेभ्यः विग्रहो प्रणाष्टो न भवतु इति शिलायं स्वीकृता। नंदी विग्रहोऽयं त्रिपाद परिमित उन्नतो वर्तते। प्रतिवर्षम् अमरनाथ यात्रायै लक्षाधिक जनाः समागच्छन्ति। एतादृशे
एतादृशे पुण्यक्षेत्रे मैसूरु शिल्पिना रचितानन्देः विग्रहस्य प्रतिष्ठापना कर्णाटकस्य अभिमान आस्पदो विचारः कर्णाटकस्य अभिमानास्पदो विचारः। अयोध्यायां बालरामं केदारनाथ क्षेत्रे आचार्य शंकर प्रतिमां नवदेहल्याः भारतद्वारे नेताजी सुभाष चंद्र बोस विक्रम च अरुण योगीराजः अनिर्माण प्रिय श्रोतारः अग्रे सरा निर्वाचन फलितांशो बहु व्याहरति लोकसभा निर्वाचनानि सुसम्पन्नानि उभयोः पक्ष समूहयोः युगपल्लाभालाभौ दृश्येते तावेव इदानीं विमृश्यते एनडीए पक्ष समूह चतुःशताधिकानि स्थानानि प्राप्स्यामि इति घोषितवान् आसीत्। स्वस्ति स्यात् इति विश्वास आत्मनि अति विश्वासो न फलति किंतु मोदीवर्य नेत्रिकः पक्ष समूह बहुमतं प्राप्य प्रतिद्वन्द्विनम् इंडी पक्ष समूहं बहुमतात् वारयितुम् अशक्नोति। 95,200 स्थानानि प्राप्स्याम्येव इति वदन् इंडी पक्ष समूह परास्तः। मोदीवर्यः तृतीयं वारं पुनः प्रधानमंत्री भविष्यति। एष एव अस्ति महान् विक्रमः। भारतीय जनता पक्षः स्वयं 40,अधिक-200 स्थानानि प्राप्नोत् अपि च अभवत् एकः एव बृहत्तमः पक्षः। एवं सत्यपि सर्वकारं रचयितुं पर्याप्तं बहुमतं नाप्नोत्। टीडीपी जेडीयू पक्षयोः साहाय्येन एनडीए पक्ष समूह बहुमतं प्राप्तवान्। फलतः भारतीय जनता पक्षः नीतीश चंद्र बाबू नायडू वर्ययोः अनुग्रहाकांक्षी भूत्वा एव 5 वर्षाणि स्थास्यति। उक्तो उभौ राजराजौ इव भविष्यति। कांग्रेस पक्षो नीतीश चंद्र बाबू नायडू वर्यौ समाकृत्य स्वाभिमुखौ कृत्वा स्वसर्वकारं स्थापयितुं यत्मानोऽस्ति। एषैव प्रजाप्रभुत्वस्य पराभवः। यद्यपि राहुलाखिलेशौ सख्यं कृत्वा उत्तर प्रदेशे भारतीय जनता पक्षस्य अपेक्षया अधिकानि स्थानानि प्राप्तवन्तो तथापि इंडी पक्ष समूहं बहुमतस्य अन्तिके नेतुं न शक्नुताम्। विकसित भारत निर्मित्सुः मोदीवर्यः पुनः प्रधानमंत्री भूत्वा भारतस्य अर्थव्यवस्थां जगति तृतीयं स्थानं प्रापयति। लाभालाभौ समौ कृत्वा समदर्शी भवतु। प्रिय श्रोतारः, अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनव वार्ताभिः सह श्वः। तावत् मंगलम भवतु। साथियों, यदि आप पहली बार इस चैनल को देख रहे हो तो सब्सक्राइब करेंगे, बेल आइकन बटन करेंगे और अन्य तमाम संस्कृत अनुरागियों तक आप इसे शेयर करेंगे। नमो नमः।